येनीः सुदुघाय घृतश्च्युताः ऋषिभिः सम्भृतो रसो ब्राह्मणेष्वमृतम् हितम् पावमानीर्दिशन्तु न इमम् लोकमथो अमुम् कामान् समर्थयन्तु नो देवीर्देवैः समाहिताः येन देवाः पवित्रेणात्मानम् पुनते सदा तेन सहस्रधारेण पावमान्यः पूनन्तु माम् राजापत्यम् पवित्रम् शतोऽध्यामम् हिरण्मयम् तेन ब्रह्मविदो भयम् भूतम् ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु स्वस्त्या वरुणः समीत्या यमो राजा प्रवृणाभिः पुनातु मा जातवेद ऊर्जयन्त्या पुनातु ऋषयस्तु तपस्ते पुस्सर्वे स्वर्गजिगीषवः तपन्तस्तपसोऽग्रेण पापमानीर्वचो ब्रुवन् यन्मे गर्भे वसतः पापमुग्रं यच्चायमानस्य च किञ्चिदन्यत् जातस्य च यच्चापि च वर्धतो मे तत्त्वावमानीभिरहं पुनामि माता पित्रोर्यन्न कृतं वचो मेजस्थावरं जङ्गममा बभूव विश्वस्य तत्र हृषितं वचो मे तत्त्वावमानीभिरहं पुनामि गोघ्नास्तस्करत्वात् स्त्रीवधाद्यच्च किल्बिषम् पापकं च चरणेभ्यस्तत्त्वावमानीभिरहं पुनामि ब्रह्मवधात् सुरापानात् स्वर्णस्तेयात् वृषलिगमनमैथुनसङ्गमात् गुरोर्दाराधिगमनाच्च तत्त्वावमानीभिरहं पुनामि बालघ्नान् मातृपितृवधात् भूमितस्करात् सर्ववर्णगमनमैथुनसङ्गमात् पापेभ्यश्च प्रतिग्रहात् सद्यः प्रहरति सर्वदुष्कृतं तत्त्वावमानीभिरहं पुनामि क्रयविक्रयाद्योनिदोषात् भक्षात् भोज्यात् प्रतिग्रहात् असम्भोजनाच्चापि नृशंसं तत्त्वावमानीभिरहं पुनामि दुर्यष्टं दुरधीतं पापं यच्चाज्ञानतो कृतम् अयाजिताश्चासंयाज्ञास्तत्त्वावमानीभिरहं पुनामि अमन्त्रमन्नं यत्किञ्चिद्धूयते च हुताशने संवत्सरकृतं पापं तत्त्वावमानीभिरहं पुनामि ऋतस्य यो न यो मृतस्य धाम विश्वा देवेभ्यः पुण्यगन्धाः तान आपः प्रवहन्तु पापं शुद्धा गच्छामि सुकृतामुलोकं तत्त्वावमानीभिरहं पुनामि पावमानी स्वस्त्यजनीर्याभिर्गच्छति नान्दनम् पुण्यांश्च भक्षान् भक्षयत्यमृतत्वं च गच्छति पावमाने पितॄन् देवान् ध्यायेभ्यश्च सरस्वतीम् पितॄंस्तस्योपवर्तेत क्षीरं सर्पिर्मधूदकम् पावमानं परं ब्रह्म शुक्रं ज्योतिः सनातनम् ऋषींस्तस्योपतिष्ठेत क्षीरं सर्पिर्मधूदकम् पावमानं परं ब्रह्म ये पठन्ति मनीषिणः सप्तजन्म भवेद्विप्रोधनाढ्यो वेदपारगः दशोत्तराणि पापमानि शतानि षट् एतज्जुह्वं जपेन्मन्त्रं घोरमृत्युभयं हरेत् एतत्पुण्यं पापहरं रोगमृत्युभयापहम् पठतां शृण्वतांश्चैव ददाति परमां गतिम् शतधारमुत्समक्षीयमाणं विपश्चितं पितरं वक्त्वानां वेणिं वदन्तं पित्रोरुपस्थेतं रोदसी पिप्रतं सत्यवाचम्
ऋचो अक्षरे परमे व्योमन्यस्मिन् देवाधिविश्वे निषेदुः यस्तन्न वेद किकृचा करिष्यति यगित्तद्विदुस्त इमे समासते शान्ता पृथिवी शिवमन्तरिक्षं द्योर्नो देव्यभयन्नो अस्तु शिवादिशः प्रदिश उद्दिशो न आपो विद्युतः परीपान्तु सर्वतः शान्तिः शान्तिः शान्तिः